हरि ओम् नमस्सर्वेभ्यः अद्य षोडशी कक्षार्थं सर्वेभ्यः स्वागतं सो वेलकम यू ऑल फॉर 16th सेशन ऑन ऑनलाइन संस्कृत क्लासेस फॉर गीता सोपनम लेवल 1 अस्तु वयं प्रारभामहे तत्पूर्वं पुनरावर्तनम् इत्यत्र ह्यस्तन कक्षायां वयं उपसर्ग नियमान् वयं दृष्टवन्तः तथैव काञ्चन अभ्यासानपि वयं कृतवन्तः अत्र द्वाविंशति उपसर्गाः सन्ति तैः सह अलम् अन्तर् बहिर् एते अपि उपसर्गाः भवन्ति इत्यपि वयं दृष्टवन्तः अनन्तरं स्वीकरोति सज्जीकरोति उष्णीकरोति एवम् एतादृशशब्दानपि वयं दृष्टवन्तः अनन्तरं ये नियमाः इत्युक्ते यदि केचन उपसर्गाः कस्माचित् धातोः प्राक् भवति तर्हि धातोः पदपरिवर्तनं भवितुं कदाचित् धातोः पदपरिवर्तनमपि भवति यथा आत्मनेपदि भवति चेत् तस्य धातोः परस्मैपदिरूपं भवति उपसर्गयोजनेन तथैव उपसर्गयोजनेन यदि परस्मैपदि भवति तस्य आत्मनेपदिरूपमपि प्राप्नोति यथा जयति विजयते रमति क्षम्यतां रमते विरमति एवं रूपाणि भवन्ति इत्यपि वयं दृष्टवन्तः अद्य नूतनपाठः अस्ति पञ्चविंशतितमपाठः योगक्षेमं वहाम्यहम् इति अत्र इदं शीर्षकम् एतस्मात् श्लोकात् स्वीकृतमस्ति अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् इत्यत्र योगक्षेमं वहाम्यहम् इति शीर्षकमस्ति अत्र अवधेयं किम् इत्युक्ते योगक्षेमम् इत्येव अत्र वहामि इत्यपि वयं जानीमः अनन्तरम् अहम् इत्यपि वयं जानीमः अहं वहामि इति वयं जानीमः अत्र नूतनरूपमेकमस्ति अत्र योगक्षेमम् इति परन्तु अत्र वस्तुतः पश्यामश्चेत् योगक्षेमम् इत्यस्य प्रातिपदिकं योगक्षेम इति अस्ति तत्तु पुल्लिङ्गशब्दः भवति योगक्षेमः इति प्रथमविभक्तिरूपं भवति योगक्षेमः परन्तु अत्र योगक्षेमम् इति रूपम् अस्ति किमर्थम् एवं रूपम् अस्ति अनन्तरम् एतस्य रूपस्य नाम किम् अनन्तरम् एतस्य रूपस्य प्रयोजनम् अर्थः कः तत्सर्वम् अस्मिन् पाठे वयं पठामः अत्र एतादृशरूपाणि यत्र भवन्ति तेषां नामानि प्रायः द्वितीयाविभक्तिरूपाणि इति वक्तुं शक्नुमः अतः इतः आरभ्य अस्मिन् पाठे द्वितीयाविभक्तेः परिचयः जायते अत्र प्रथमं वयं द्वितीयाविभक्तिः अस्मिन् पाठे वयं द्वितीयाविभक्तिरूपाणि कानि अनन्तरं तेषां प्रयोगः कुत्र भवन्ति अनन्तरं कांश्चन अभ्यासान् वयम् अपि वयं कुर्मः अत्र प्रथमं द्वितीयाविभक्तिरूपाणि इति पश्यामश्चेत् यथापूर्वं प्रथमाविभक्तेः आसन् तथैव अत्रापि द्वितीयाविभक्तेः अपि भवन्ति उदाहरणार्थं प्रथमाविभक्ति एकवचन आकारान्तपुल्लिङ्गशब्दः वेदः अस्ति तस्य द्वितीयाविभक्तिरूपं वेदम् इति भवति अनन्तरं द्विवचने वेदौ बहुवचने वेदान् प्रथमाविभक्तौ वेदः वेदौ वेदाः द्वितीयाविभक्तौ वेदं वेदौ वेदान् तथैव इकारान्तशब्दः कविशब्दस्य कविं कवी कवीन् अनन्तरं गुरुशब्दस्य गुरुं गुरु गुरून् अनन्तरं पितृशब्दस्य पितरं पितरौ पितॄन् कर्तृशब्दस्य कर्तारं कर्तारौ कर्तॄन् एवं पुल्लिङ्गशब्दानां रूपाणि भवन्ति तथैव स्त्रीलिङ्गे आकारान्तस्त्रीलिङ्गरूपाणि मालाशब्दस्य मालां माले मालाः इकारान्तमतिशब्दस्य मतिं मती मतीः ईकारान्तनदीशब्दस्य नदीं नद्यौ नदीः
अनन्तरम् ईकारान्त श्रीशब्दस्य श्रियं श्रियौ श्रियः, अनन्तरम् उकारान्त धेनुशब्दस्य धेनुं धेनु धेनु क्षम्यतां धेनुः, अनन्तरम् ऊकारान्तस्त्रीलिङ्गशब्दस्य ऊकारान्तस्त्रीलिङ्गवधूशब्दस्य वधू वध्वौ वधूः, अनन्तरं ऋकारान्तस्त्रीलिङ्गशब्द मातृशब्दस्य मातरं मातरौ मातृः, एवं स्त्रीलिङ्गरूपाणि भवन्ति. नपुंसकलिङ्गे अकारान्तनपुंसकलिङ्गे अयनशब्दस्य अयनम् अयने अयनानि, इकारान्तदधिशब्दस्य दधि दधिनी दधीनि, अनन्तरम् उकारान्तवस्तुशब्दस्य वस्तु वस्तूनि वस्तूनि, एवं रूपाणि भवन्ति. अत्र पश्यामश्चेत् अत्र इकारान्त उकारान्त नपुंसकलिङ्गशब्दौ विना अन्य शब्दाः ये सन्ति एकवचने, तेषां सर्वेषाम् अन्ते मकारः भवति. अत्र वेदं कविं गुरुं पितरं कर्तारम्, अनन्तरं मालां मतीं नदीं श्रियं धेनुं वधूं मातरम् अयनम्. अत्र नपुंसकलिङ्गे इकारान्त उकारान्त शब्दौ विना अन्ये शब्दाः सर्वे अपि मकारान्ताः भवन्ति. सो आल् द वर्ड्स् अदर् देन् इकारान्त उकारान्त नपुंसकलिङ्ग एकवचन फार्म्स्, आल् अदर् एकवचन फार्म्स् विल् हव् मकार इम् अट् द एण्ड्. दट् इस् वन् वे टु रिमेम्बर्. अण्ड् सेकेण्ड् थिङ्ग् इस् आल् द द्विवचन फार्म्स् विल् आक्चुलि फालो द प्रथमाविभक्ति. अत्र प्रथमाविभक्तौ अपि वेदौ, द्वितीयाविभक्तौ अपि वेदौ, अनन्तरं कवि गुरु पितरौ कर्तारौ माले मती नद्यौ श्रियौ धेनु वध्वौ मातरौ अयने दधिनी वस्तूनि, एवं भवन्ति. अत्र एतेषां प्रथमाविभक्तिरूपाणि अपि एतानि रूपाणि एव तत्रापि भवन्ति. तदेकः विषयः. तृतीयः विषयः, पुल्लिङ्गे बहुवचनरूपाणि सर्वेषां रूपाणाम् अन्ते नकारः भवति. सो आल् द वर्ड्स् आफ् बहु पुल्लिङ्ग बहुवचन वर्ड्स् विल् एण्ड् वित् नकार इन् द द्वितीयाविभक्ति. उदाहरणं वेदान् कवीन् गुरून् पितॄन् अण्ड् कर्तॄन्. And the next thing is, in the Napumsakalingam, all the forms like Ekavachanam, Divivachanam, Bahuvachanam, they actually follow, they will be same as the Prathamavibhakti. In Prathamavibhakti also, it is, in Prathamavibhakti also the forms are Ayanam, Ayane, Ayanani, and Dvitiyavibhakti also Ayanam, Ayane, Ayanani. And similarly, in Napumsakalinga, Ikaranta Dadi Shabdasya Api, Dadi, Dadi, Dadini, Dadini, the same in ditya also dadi dadini dadini. Similarly vastu shabdasya api vastu vastuni vastuni. Similarly ditya vibhakti also same, the vastu vastuni vastuni. So the napumsakalingam, nothing special to remember, it's all same as prathama vibhakti. Only the thing is that in the strilinga the forms are little different. The all the forms will have visarga, and the before visarga it will have a longer letter. So malaha matihi nadihi anatam atra, the shri shabda is the exception. Shriyaha anantram dhenuhu vaduhu matruhu. So this is just if you forget certain forms, just by remembering these things it will help to certain level to remember those forms. Okay, let me just go ahead. Atra agrima vishayah, sarvanama shabdanam api etadrusha dvitiya vibhakti rupani bhavanti. Udaharanartham saha tau te, tesham dvitiya vibhakti rupani tam tau tan.
Similarly, sa te taha, tam te taha, and eshaha is same as saha, only prefixed with a. Etam, etau, etan. For esha, again it's prefixed with a from sa. Esha, ete, etaha. For them, the dvitiya forms will be etam, ete, etaha. And aham shabdasya. Aham avam vayam and maam avam asman. Similarly, bhavat shabdasya pulinga rupam bhavan bhavanto bhavantaha. Tasya dvitiya vibhakti rupam bhavantam bhavanto bhavantaha bhavataha. Similarly, bhavati shabdasya bhavati bhavatyau bhavatyaha bhavatim bhavatyau bhavatihi. Anantaram tvam shabdasya tvam युवाम यूयम त्वाम युवाम युष्मान. अनंतरं तत् शब्दस्य नपुंसकलिंगे रूपं तत् ते तानि नपुंसकलिंगे रूपाणि समानानि अतः तत् ते तानि एव द्वितीयविभक्तौ अपि. अनंतरं एतत् एते एतानि अत्रापि समानानि एतत् एते एतानि द्वितीयविभक्तौ. अनंतरं कः का किम् इत्यत्र कः इत्यस्य कः कौ के तेषां रूपाणि द्वितीयविभक्तौ कं कौ कान्. अनन्तरं का का के काः तेषां रूपाणि कां के काः. अत्र किम् इति नपुंसकलिङ्गे शब्दः तस्य द्वितीयविभक्तिरूपं समानं भवति किं के कानि किं के कानि. अनन्तरं सर्वः पुल्लिङ्गे शब्दः सर्वः सर्वौ सर्वे तस्य द्वितीयविभक्ति सर्वं सर्वौ सर्वान्. अनन्तरं सर्वा इति स्त्रीलिङ्गरूपं सर्वा सर्वे सर्वाः प्रथमाविभक्तौ द्वितीयविभक्तौ सर्वां सर्वे सर्वाः. तथैव नपुंसकलिङ्गे सर्वं सर्वे सर्वाणि तथैव द्वितीयविभक्ति सर्वं सर्वे सर्वाणि. सो एवं सर्वनाम पदानां द्वितीयाविभक्तिरूपाणि भवन्ति. अत्र वयम् एतान् उपयुज्य वयं यदि अभ्यासं कुर्मः एतेषां स्मरणं सम्यक् भवति अस्माकं कृते. अस्तु वयम् अग्रे गच्छामः. अत्र एतावत्पर्यन्तं वयं द्वितीयाविभक्तिरूपाणि वयं दृष्टवन्तः. सो वी हाव् सीन् टिल् नौ द फार्म्स् आफ् द्वितीयाविभक्ति फार्म्स्. सो इदानीं वयं पश्यामः कुत्र द्वितीयाविभक्तेः प्रयोगः कुत्र भवति इति वयम् इदानीं पश्यामः. अत्र पश्यामश्चेत् किं प्रश्नस्य उत्तरे तद् उत्तरवाचकशब्दात् द्वितीयाविभक्तिर्भवति. सो this topic is about where to use these forms, whatever forms we have read till now. So where do we use them? The first case is when we raise a question of kim, it means what, to a sentence or statement, the whatever answer we get, that answer should be in the dvitiya. So atra kim prashnasya uttare dvitiya bhavati. So example, बालकः पठति बालकः पठति बाय् रीड्स्. सो वेन् वि मे वेन् वि एड् ए क्वशिन् वाट् डस् द बाय् रीड् लैक् बालकः किं पठति. सो वाट् डस् द बाय् रीड् अत्र किम् इत्यस्य प्रश्नपदस्य उत्तरं यत् पदं भवति तत् पदस्य द्वितीयरूपं भवति. उदाहरणं बालकः किं पठति पाठः पठति पाठः. सो अत्र पाठः इत्यस्य शब्दस्य द्वितीयरूपं भवति बालकः पाठं पठति. तथैव बालकः किं पठति श्लोकः बालकः श्लोकं पठति. अत्र पश्यामश्चेत् पाठः श्लोकः इति प्रथमाविभक्तिरूपे एतयोः द्वितीयाविभक्तिरूपाणि रूपे पाठं श्लोकम् एवं भवतः. अत्र बालकः पाठं पठति बालकः श्लोकं पठति.
अनन्तरं गीता, अत्र बालकः किं पठति, बालकः गीतां पठति, अत्र गीतां इत्यत्र गीताशब्दस्य द्वितीयविभक्तिरूपम्। अत्र सुलभतया स्मरणार्थं यदि वयं किम् इति प्रश्नं कुर्मः एकं वाक्यं प्रति, तत् किं प्रश्नस्य उत्तरं यत् पदं भवति तस्य पदस्य द्वितीयाविभक्तिरूपं भवति। सो वेन् वि मेक् क्वश्चन् लैक् वाट् डस् द बाय् रीड्, वाट् अवर् आन्सर् वि गेट् दट् आन्सर् द वर्ड् आफ् दट् आन्सर् विल् गेट् द द्वितीया फार्म्। सो हियर् द एक्साम्पल् इस् पाठः गीता अण्ड् श्लोकः। सो फार् देम् द द्वितीया फार्म्स् विल् बि पाठं श्लोकं गीता। इदानीं पिता नयति, द फादर् केरीस्। सो पिता किं नयति, वाट् डस् द वाट् डस् फादर् केरी। तत्र उत्तरं स्यूतः, पिता स्यूतं नयति। सो वाट् डस् फादर् केरी, फादर् केरीस् द बेग्। तत्र स्यूतः बिकम्स् स्यूतं, दट् इस् अ द्वितीयविभक्ति फार्म्। अनन्तरं पिता किं नयति, तस्य उत्तरं पेटिका। अत्र पेटिकाशब्दस्य द्वितीयाविभक्तिरूपं, पिता पेटिकां नयति। अत्र सामान्यतया अत्र बालकः पाठं पठति इत्यत्र पठति इति क्रियापदमस्ति। तत् क्रियापदं प्रति वयं यदि कः प्रश्नं कुर्मः, कः इति प्रश्नं यदि कुर्मः, तस्य उत्तरं प्रथमाविभक्तिः भवति। किम् इति प्रश्नं कुर्मश्चेत् तस्य उत्तरं द्वितीया भवति। उदाहरणार्थं पठति इति क्रियापदम् अस्ति, कः पठति, हू रीड्स्, बालकः पठति, द बाय्, बालकः इस् द बाय् रीड्स्। सो इयर् बालकः गेट्स् द प्रथमाविभक्ति फार्म्। सो तथैव बालकः पठति, बालकः किं पठति, सो वाट् डस् द बाय् रीड्स्, सो द आन्सर् विल् बि पाठः, द पाठं विल् बि द द्वितीया फार्म्। सो बेसिकलि वेन् वि रैस् अ क्वश्चन् आफ् कः, इट् गिव्स् आन्सर् आफ् प्रथमा। वेन् वि रैस् अ क्वश्चन् आफ् किम्, इट् गिव्स् द आन्सर् आफ् द्वितीया। अस्तु, किञ्चित् अग्रे गच्छामः। अत्र द्वितीयः नियमः कुत्र इति गमनागमनप्रश्नस्य उत्तरे अपि द्वितीयाविभक्तिर्भवति। यदि वयम् एकस्मिन् वाक्ये गमनं वा आगमनं वा क्रिया भवति, तद्वाक्यं प्रति यदि वयं कुत्र इति पदम् उपयुज्य प्रश्नं कुर्मः, तस्य प्रश्नस्य उत्तरं यद् भवति, यत् पदं भवति, तस्य पदस्य द्वितीया भवति। उदाहरणार्थं बालकः गच्छति, अत्र गच्छति इति गमनक्रिया, सो एक्षन् आफ् गोयिङ्ग् आर् कमिङ्ग्। सो वेन् एवर् देर् इस् एक्षन् आफ् गोयिङ्ग् अण्ड् कमिङ्ग् इन् द स्टेट्मेण्ट् अण्ड् वेन् वि हास्क् द क्वशन् लैक् वेर् इन् दट् स्टेट्मेण्ट्, द आन्सर् वाट् एवर् वि गेट् दट् विल् बि इन् द द्वितीया फार्म्। लैक् बालकः गच्छति, द बाय् गोस्। Now, when we make question like balakaha kutra gachati, where does the boy go? So, in this case, whatever answer we get, that will be in the dvitiya. So, balakaha kutra gachati, vidyalayaha is the answer. So, for that vidyalaya, dvitiya form will be vidyalayam. Balakaha vidyalayam gachati. Balakaha kutra gachati, where does the boy go? Balakaha vidyalayam gachati. Boy goes to school. Idanim pita agachati, the father comes. पिता कुत्र आगच्छति, वेर् डस् द फादर् कम्, ऐ मीन् वेर् डस् द फादर् कम् टु, उत्तरं गृहं, हि कम्स् टु होम्। सो पिता गृहम् आगच्छति, अत्र गृहम् इति नपुंसकलिङ्गरूपं, नपुंसकलिङ्गशब्दः, तस्य द्वितीया प्रथमा समानौ स्तः, अतः गृहम् एव भवति, अतः पिता गृहम् आगच्छति इति उत्तरं भवति। इदानीं माता दीपं नयति, अत्र नयति इत्यत्र केरियिङ्ग् इति भवति, परन्तु अत्रापि गमनं वा आगमनं वा भवति। सो हियर् आल्सो देर् विल् बि अ, इफ् देर् इस् ए एक्षन् आफ् गोयिङ्ग् आर् कमिङ्ग् ड्यूरिङ्ग् द एक्षन् आफ् नयति, देन् वी केन् आस्क्, एक्चुलि आस्क् द क्वशन् लैक् माता दीपं कुत्र नयति, सो वेर् डस् द मदर् केरीस् द लेम्प्। अत्र प्रश्नः देवालयः, सो तस्य द्वितीयरूपं माता दीपं देवालयं नयति, मदर् टेक्स् द लेम्प् टु द टेम्पल्।
अत्र एव एवं किम् इति प्रश्नं कुर्मश्चेत् उत्तरपदे द्वितीयविभक्तिरूपं भवति, तथैव यदि कुत्र इति प्रश्नं गमनागमनवाक्ये वयं कुत्र इति प्रश्नं यदि कुर्मः तस्य उत्तरमपि द्वितीयविभक्तौ भवति। अस्तु, वयम् अग्रे गच्छामः। अत्र एवमेव अत्र सामान्यतया अन्येभ्यः विभक्तिभ्यः अपेक्षया द्वितीयविभक्त्यां नियमाः अनेके भवन्ति। सो वेन् वि कम्पेर् टु अदर् विभक्तीस् द द्वितीयाविभक्तिनियमास् विल् बि लिटिल् मोर् आर् मे बि लिटिल् सम्टैम्स् काम्प्लेक्स्। सो मे बि विल् ट्रै टु अण्डर्स्टाण्ड् स्लोलि। सो देर् आर् फ्यू मोर् रूल्स् लैक् दिस्। अत्र वदति पृच्छति, यदि एतादृशक्रियापदानां प्रयोजनं भवति, प्रयोगः भवति, तत्र यं प्रति एताः क्रियाः भवन्ति तस्य शब्दस्य अपि द्वितीयविभक्तिर्भवति। सो बेसिकलि वेन् वि यूस् वदति आर् पृच्छति आर् एनी सिमिलर् क्रियापदास्, सो अगेन्स्ट् हूम् आर् वित् हूम् we are doing that action, that person or that object will also become dvitiya vibhakti form. Example, shikshakah prashnam prichati. Atra shikshakah prichati, shikshakah kim prichati, prashnam prichati. So till here we are clear. So now shikshakah chatram prashnam prichati. So shikshaka asks question to the student. So basically here little difficult to understand, like we have two words which are in the dvitiya form. So first word is shikshakah prashnam prichati. So shikshaka asks question, and to whom he asks, that object or person will also get dvitiya form. Like shikshakah chatram prashnam prichati, or shikshakah chatram prichati, he asks student. And tathaiva balakah uttaram vadati, balakah kim vadati, uttaram vadati. Atra uttaram iti dvitiya vibhakti rupam. Idani to whom he answers, to whom he gives a answer, so that object or person will also get dvitiya form. Example, balakah shikshakam uttaram vadati. So boy tells answer to the shikshaka. But here there may be a question like shikshakah chatram prashnam prichati. So here shikshaka asks student the question. So here to whom the shikshaka is asking, that is general in the dvitiya, but here there are two dvitiyas like chatram prashnam. So basically this kind of conflicts can be avoided only by the sandarbhas, by seeing the context of the statement and the meaning of the words, then we can understand them, to whom the question is asked. So these are the like this, there are whatever words which we see similar, like vadati, prichati and other words. In all those words, to whom or to against whom or to whom we are making that action, that person or object will get the dvitiya. Next is there are couple of kriyapadams, adhivasati, upavasati, anuvasati, avasati, and similarly adhitishtati, adhishete, and there are couple of few more kriyapadams like this. Etesham prayoge api dvitiya vibhaktir bhavati. सामान्यतया वसति इति स्वीकुर्मश्चेत् अहं ग्रामे वसामि, अहं नगरे वसामि. अत्र नगरे ग्रामे इति सप्तमी विभक्तिर्भवति. परन्तु यदि अत्र अधि वा उप वा अनु वा आ वा भवति वसति धातोः पूर्वं, तर्हि तत्र ग्रामे बिकम्स् ग्रामम् and nagare becomes nagaram. Like instead of using saptami, we will be using dvitiya.
So only in these four cases of vasati, adhi vasati, upavasati, anuvasati, avasati. Aham nagaram adivasami, aham nagaram upavasami, aham nagaram anuvasami, aham nagaram avasami. Similarly for tishtati, again wherever it's again meaning same like vasati. When we use adhi tishtati, we will be using dvitiya, like aham nagaram adhitishtami. Tateva adishete. So we'll see some couple of examples. Vyagraha vanam adivasati. So vyagra stays at the vanam. And similarly, krishakaha gramam adhitishtati. He stays at the farmer stays at the village. And harihi vaikuntam adishete. Hari stays at the vaikuntam. So like this, generally all these kriyapadams means the same, like staying or residing or ruling, that is how it means. Evameva agrima nemaha api asti. Edi vayam sarvataha paritaha ubayataha etesham shabdanam prayogaha bhavati tarhi tatra api dvitiyaha bhaktir bhavati. So sarvataha means all sides and paritaha is surround or around and ubhayataha is both sides. So udaharanartham griham sarvataha andhakaraha asti. So basically all the sides of griha is covered with darkness. Anantaram devalayam paritaha vriksha santi. Around the devalaya there are trees. And margam ubhayataha vrikshas santi. On both sides of the road, the trees are there. Satra sarvataha paritaha ubhayataha etesham prayoge dvitiya prayuktasti. Atra griham iti dvitiya rupam, devalayaha tasya dvitiya devalayam, margaha tasya dvitiya margam. Evam dvitiya prayogaha bhavati. Tateva yadi vina ityasya prayogaha bhavati tatrapi dvitiya bhavati. Udaharanartham jalam vina meenaha na jivanti. So fishes doesn't live without water. And similarly suryam vina prakashaha na bhavati. Without sun there will not be any prakasha. Anantaram eshaha vina mitram na kridati. So this boy or this person will not play without friend. Atra vina iti sarvada anantaram eva padasya anantaram bhavati dina kadachit purvam api bhavati. Yata eshaha vina mitram na kridati athva eshaha mitram vina na kridati. So evam ete eva nemaha prathamam kim prashnasya uttaram dvitiya kutra prashnasya uttaram dvitiya anantaram vadati pruchati etetayoho prayoge athva etasmin harte e kriya yani kriyapadani santi tesham prayoge yam prati tam kriya kriyate tatra dvitiya bhavati. Anantaram adivasati upavasati anuvasati avasati adhitishtati adishete etadrusha kriyapadanam prayoge dvitiya bhavati. Anantaram sarvataha paritaha ubhayataha vina etesham shabdanam prayoge api dvitiya bhavati. Atra yadi vayam etan niyaman vayam samyak janimaha ayam patah sulabha bhavati. Atra krishnaha asti panchajanyah asti. Krishna panchajanyam dhamati. So he blows panchajanyam. Atra panch krishna kim dhamati panchajanyam dhamati. Anantaram bhishmah asti sena asti. Bhishmah senam nayati. He leads the army. Bhishma kim nayati senam nayati. Anantaram krishna vamshim vadayati. Krishna kim vadayati krishna vamshim vadayati. Atra evam abhyasan
एवम् अवगन्तुं वयं शक्नुमः। अत्र सारथिः रथं चालयति, सज्जनः गुणं पश्यति, योगी इन्द्रियनिग्रहणं करोति, क्रोधः सम्मोहं जनयति, एकलव्यः गुरोः मूर्तिम् अर्चति। इत्यत्र रथं, गुणम्, इन्द्रियनिग्रहणं, सम्मोहं, मूर्तिम् एतानि रूपाणि द्वितीयाविभक्तिरूपाणि। अत्र एतत् सर्वं वयं स्वयमेव पठित्वा अवगन्तुं शक्नुमः। अत्र एकवारं रूपाणाम् अभ्यासं वयं कुर्मः। अतः यतोदाहरणं रिक्तस्थानं पूरयत इत्यत्र एकवचनं द्विवचनं बहुवचनानां रूपाणि द्विवचने दत्तानि सन्ति, द्वितीयाविभक्तौ दत्तानि सन्ति। अत्र सौचिकः, सौचिकं, सौचिकौ, सौचिकान्। सौचिकः पुल्लिङ्ग अकारान्त पुल्लिङ्गशब्दः सौचिकशब्दः, तस्य द्वितीयाविभक्तिरूपं सौचिकं, सौचिकौ, सौचिकान्। अनन्तरं विषयः अकारान्त पुल्लिङ्ग विषयशब्दः, तस्य द्वितीयाविभक्तिरूपाणि विषयं, विषयौ, विषयान्। एवं वयम् अभ्यासं कुर्मः, यदि शक्यते कानिचन वाक्यानाम् अभ्यासं वयं कुर्मः। अत्रापि तृतीय अभ्यासः उदाहरणं दृष्ट्वा रिक्तस्थानानि पूरयत इति। इत्यत्र आवरणे प्रातिपदिक, क्षम्यतां, प्रथमाभक्तिरूपं दत्तमस्ति। व्यासः कथा लिखति, अत्र कथा इत्यस्य द्वितीयरूपं भवति, व्यासः कथां लिखति। तथैव एताः गुरुः प्रणमति, एताः गुरुं प्रणमति, गुरुम् इति द्वितीयाविभक्तिरूपम्। एवं वयं वदामः, प्रत्येकैकः अपि वाक्यद्वयं वदामः। अत्र चतुर्थ अभ्यासः कोष्टकं दृष्ट्वा वाक्यानि लिखत इत्यत्र त्वं कथां लिखसि, अत्र त्वं कथा लिखसि, अत्र त्वं कथां लिखसि। अनन्तरं युवां कविते लिखतः, अत्र कविते इति द्वितीया, तस्य परिवर्तनं, द्विवचनं, तस्य परिवर्तनं नास्ति। तथैव यूयं समाचाराः लिखत, अत्र समाचारः इति पुल्लिङ्गशब्दः, तस्य द्वितीयरूपं समाचारान् इति भवति। स एवम् अवशिष्टवाक्यानपि वयं गृहपाठरूपेण वयं लिखामः। अत्रापि कोष्टके विद्यमानानां शब्दानां द्वितीयाविभक्तिरूपैः रिक्तस्थानानि पूरयत इति अस्ति। एतम् अभ्यासमपि वयं गृहपाठरूपेण कर्तुं शक्नुमः, यदि प्रश्नः भवति चेत् वयं प्रष्टुं शक्नुमः। अग्रिम अभ्यासः अस्तु, सर्वनामपदानाम् अभ्यासः भवति अग्रे, तम् अभ्यासं वयम् अग्रिमकक्षायां पश्यामः। अत्र एतावत्पर्यन्तं प्रश्नः अस्ति वा, वयं समापयामः। अद्यतनसङ्क्षेपः, पञ्चविंशतितमपाठः योगक्षेमं वहामि अहम् इत्यस्मिन् पाठे द्वितीयाविभक्तिः रूपाणि वयं ज्ञातवन्तः। द्वितीयाविभक्तिः इत्युक्ते का, तस्य रूपाणि कानि, अनन्तरं तेषां प्रयोगः कुत्र करणीयः, एवं वयं नियमान् वयं ज्ञातवन्तः अद्य। एवमेव अग्रिम कक्षायाम् अवशिष्ट अभ्यासानपि वयं कक्षायां कर्तुं प्रयतामहे। दट्स् आल् फ़र् दिस् सेशन्। थेङ्क्स् फ़ार् वाचिङ्ग् दिस् आन्लैन्। प्लीस् सब्स्क्रैब् टु दिस् चेनल् संस्कृत दाट् टुडे टु वाच् मोर् वीडियोस् लैक् दिस्, and share this video with your friends and interested people and group, and please make use of the comment section below the video to post any queries or feedback on this Gita Sopanam series. You can also post any worked out exercises and answers in the comment section, and please like the video if you like this, and thank you, thanks for watching. Let's meet in the next session. Dhanyavadaha.